ब्रह्मणा ब्रह्मणस्पदानश्रीमन् मोदिभिः दशादनम्। ॐ श्रीमहागणपतये नमः। ॐ वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभा नैवेद्यं कुरु मे देव सर्वकार्याणि साधय। सुमुखस्य कपिलः गजकर्णिकः लम्बोदरस्य विकट विघ्नराजो विनायकः धूमकेतुदुर्घ्नाक्षः बालचन्द्रो गजानः वक्रतुण्डस्वपहन्नो हेयाम्बस्कन्दपूर्वजः। षोडशैतानि नामानि எப்படே சுனியாதபி विद्यारम्भे वाचेश प्रवेशे नगमे तदा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। ॐ तत्पुरुषाय कट्टकस्ताय विद्महे अन्नो महाकाल प्रचोदयात्। महाकालाय नमः। समस्तभुजां समर्पयामि। கரெக்டாக போகுது நீட்டாக. ஓம் சஞ்சமே மயச்சமே பிரியமே காமட்சமே காமட்சமே சோமனசமே பத்ராணி மேசாயஷ்டமே பசியசமே யகச்சமே வகச்சமே தவிரஞ்சமே यन्दाजमे लद्दाजमे क्षेमस्यमे चतुष्यमे विश्वञ्जमे मकच्चमे शम्भुषमे यात्राञ्जमे सूक्ष्मे वधूषमे श्रीरञ्जमे लयच्चमे मदञ्जमे अक्कुञ्जमे नामयक्षमे जीवायुष्यमे दीर्घायुतञ्जमे अनमितञ्जमे भयञ्जमे सुखञ्जमे शयनञ्जमे सुषाजमे सुदिनञ्जमे। ॐ शान्ति शान्ति शान्तिः। பூதி மட்டும் அங்கே இருக்கு. அந்த அந்த இருக்கு அருவாவுக்கு பின்னாடி. அசூயோவசபதி நீல கைவோ விலோகிதः உதயனம் கோபா அதிஷன் அதிஷன் உதஹாயः உதயன விஸ்வாபூதானி சதுஷ்டோமடயாதினः நமோஸ்து நீலக்கைவாய சகசாக்காய மிருஷே அதோயாச்சரத்வானோகம் தேभ्यो நமः சமுஞ்சதன்மனஸ்வம் उभयातिनियोज्यां याच्यदेहस्यैषवपादभगवोपान् अमदद्यजनुष्वगुं सकस्राच्य सदेशिदेनिषे शल्यानां गाशुवन् सुमनाभवं विद्यन्दनकपद्दिनौषय्यं पानवागुमुद अनेशन्नशेषव आभुषिं सङ्गतिः यादेहेतु नीरुष्टमगस्ते बभूवदेधनुः तयास्मान् तमयस्मया वैभुज नमस्ते स्वायुधाय अनाददाय तिष्ठमे बाभ्यामनेव बाहुभ्यां तव तन्वणे परीते तन्वणो ये देवस्मान् वणन्ति विश्वतः अधो जयसिद्धिस्तवाय अस्मन्निदेशितं नमस्ते अस्तु भगवान् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिभुवान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे येनाञ्जे शाञ्ज पदये नमो नमो वृक्षेभ्यः ऐदेशेभ्यः पशूनां पदये கரெக்டாக பண்ணிட்டேன். பசூனாம் பதயே நமோ கரெக்டாக அறுவாடு போகுது. தஸ்விஜாய துஷீமதே अधीनां पदये नमो नमो बभृषाव्याधि नेन्नानां पदये नमो नमो अर्येषायोपविधिने पुट्टानां पदये नमो नमो அது குச்சி பவசிகதே जगदां पदये नमो नमो रुद्राय क्षेत्राणां पदये नमो नमः सूद जागन्ध्याय वनानां पदये नमो नमो रोहिताय सपदये वृक्षाणां पदये नमो नमो मन्दिरे वाणिजगक्षाणां पदये नमो नमो भुवन्तये वायुवस्कते औषधीनां पदये नमो नमो उच्चैर्घोष या कन्दयते पदीनां पदये नमो नमः कक्षवीराय दावते तत्त्वानां पदये नमः।